श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 23 त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्यत ततः सर्वा राक्षसीन् निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरं कते राक्षस्यो भीमरूपास्तास् सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परुषया वाचा वैदेहीम् इदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे। ततस्त्वेकजडा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीम्। प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसस्तुतः नाम्ना सविश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजडा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयने कोपान् मार्जारसदृशेक्षणा येन देवस्त्रयस्त्रिंशद् देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रगसा नाम राक्षसी क्रोधमूर्छिता भर्त्सयन्ती तथा घोरम् इदं वचनमब्रवीत्। वीर्योत्सिक्तस्य शूरस्य सङ्क्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः। संवृत्तं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृत् देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमत्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसेदमे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वादिस्मायता भाङ्गे किं त्वं तस्य न दिष्टसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै भयात्। शैलाश्च शुभ्रुः पानीयं जलदाश्च यदेच्छति। तस्य नैरृतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे
बुद्धिं भार्यार्थे रावणस्य हि साधु ते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि इति श्रीमद् रामायणे सुन्दरकाण्डे 13 सर्गः।